तस्मा दशवा अजात जे रावोहा चो भयादता जगनी रे तस्मा तस्मा जाता अजा भया जगनम बरे हे क्षिप्रोक्षण देवा आया पुरुखञ्जातमग्रतः अयझन्दसाद्या रेखायश्च पुरुखम् व्यदधुः दिदा व्यदल्पयन्न स्यात्सीत् किम् बाहु किमुरूपादा उज्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः ক্রেতা ও রূতা দস্যয় জদ্বৈষ্য পদপ্যাকো যোদর অজায়তা द्रमा मनसुजा तस्चक्षोः सूर्यो अजायता श्रोत्रा द्वायुश्च प्राणश्च मुखात् अग्निराजायता नाभ्या आसीदन्त ऋक्षघोषेष्णोद्योः समवर्तता अभ्याम भूमेर् दिशाः गल्पाया पुरुखेण हविखा देवा जग्नमतन्वता सन्तोष्यात् श्रीताज्यं ग्रीक्म इदमाः शरद्दविः सप्तस्य सन् परिधय स्त्रीः सप्त समिधः कृताः देवाज्नान्तान् वानावदनन् मोरुघाम् पशुम् जग्नेन जगम जन्त देवास्ताने धर्माणि प्रथम् Mania.

स्यादेव मा जानमगरे वेदाहमेतम् पुरुखम् महान्तमादित्यवर्णन्तमसाः वा ते ीनान्याः पन्था विधीयते यनाया प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते तस्याजोनिम् पारि पश्यान्ति धीरास्तस्मिन् तस्थुर्भुवाराणि विश्वासो देवेभ्य आतपतिजो देवानां पूर्वो पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचम् ब्राह्मञ्झनयन्तु देवा अग्रे तदब्रुवन्नाश्व वा आजान् वा आजान ते लक्ष्मेश्च पत्न्या वहू रात्रे पार्श्वे नक्षत्राणे रूपमशेनो व्यातम् अम्बा एकान सर्वलोकाम् अम्बा एकान नमस्ते रुद्रमन्यव ऊतोत एकवे नमः ताहुव्या मोतते नमः जाते रुद्र शिवा पापकाशिनी माया गिरीशांता बीजा काशी मे खुंगिरीशांता हस्ते बिभरखस्तावे शिवांगे रित्रतांगो रोमा पुरुखं जगता शिवे नवच सात्वा गिरीशाक्ष गिरी वदामसी जाथानाः सर्वामि जगद यक्ष्मग्गो सोमना आसत्ता अद्यवो च दधे वक्ता प्रथमो देव्यो भिक्खका